हरिः ॐ नमः महामङ्गलाय सर्वमङ्गलाय नमो नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके हरे गौरी मङ्गलाय नमोऽस्तु ते। नमस्ते श्रीमङ्गलादेवी सर्वशक्तिप्रदायिनी वाञ्छातीर्थफले देवी जगन्माता नमोऽस्तु ते। जगन्माता नमोऽस्तु ते। मन्त्रतन्त्र क्रियाचार भावभक्त्या न्यथा कृतं यदर्चितं मङ्गलादेवी परिपूर्णं तदस्तु मे। परिपूर्णं तदस्तु मे। ॐ शान्ति, ॐ शान्ति, ॐ शान्तिर्नमो नमः।